श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 69तमः सर्गः। कृत्वैव मुदकं तस्मै प्रस्थितौ रामलक्ष्मणौ अवीक्षन्तौ वने सीतां पश्चिमां जग्मतुर्दिशम्। तौ दिशं दक्षिणां गत्वा शरचापासिधारिणौ अविप्रहतमैक्ष्वाकु पन्थानं प्रतिपेदतुः। गुल्मैर्वृक्षैश्च बहुभिः लताभिश्च प्रवेष्टितम् आवृतं सर्वतो दुर्गं गहनं घोरदर्शनम्। व्यतिक्रम्य तु वेगेन व्याळसिंहनिषेवितं सुभीमं तन्महारण्यं व्यतियातौ महाबलौ। ततः परं जनस्थानात् त्रिक्रोशं गम्य राघवौ क्रौञ्चारण्यं विविशतुः गहनं तौ महौजसौ। नानामेघघनप्रख्यं प्रहृष्टमिव सर्वतः नानापक्षिगणैर्युक्तं नानाव्याळमृगैर्युतम्। दिदृक्षमाणौ वैदेहीं तद्वनं तौ विचिक्यतुः तत्र तत्रावतिष्ठन्तौ सीताहरणकर्षितौ। ततः पूर्वेण तौ गत्वा त्रिक्रोशं भ्रातरौ तदा क्रौञ्चारण्यमतिक्रम्य मतङ्गाश्रममन्तरा। दृष्ट्वा तु तद्वनं घोरं बहुभीममृगद्विजं नानासत्त्वसमाकीर्णं सर्वं गहनपादपम्। ददृशा ते गिरौ तत्र दरीं दशरथात्मजौ पातालसमगम्भीरां तमसा नित्यसंवृताम्। आसाद्य तौ नरव्याघ्रौ दर्यास्तस्या विदूरतः ददृशा ते महारूपां राक्षसीं विकृताननाम्। भयदामल्पसत्त्वानां बीभत्सां रौद्रदर्शनां लम्बोदरीं तीक्ष्णदंष्ट्रां कराळीं परुषत्वचम्। भक्षयन्तीं मृगान् भीमान् विकटां मुक्तमूर्धजाम्। प्रैक्षेतां तौ ततस्तत्र भ्रातरौ रामलक्ष्मणौ। सा समासाद्य तौ वीरौ व्रजन्तं भ्रातुरग्रतः ये हि रंस्यावहेत्युक्त्वा समालम्बत लक्ष्मणम्। उवाच चैनं वचनं सौमित्रिमुपगूह्य सा अहं त्वयोमुखी नाम लब्धा ते त्वमसि प्रियः। नाथ पर्वतकूटेषु नदीनां पुलिनेषु च आयुस्सेषमिमं वीरा त्वं मया सह रंस्यसे। एवमुक्तस्तु कुपितः खड्गमुद्धृत्य लक्ष्मणः
कर्णनासास्तनं तस्याः निचकर्तारिसूदनः कर्णनासे निकृत्ते तु विश्वरं सा विनद्य च यथागतं प्रदुद्राव राक्षसी भीमदर्शना तस्यां गतायां गहनं व्रजन्तौ वनमोजसा आसेदतुरमित्रघ्नौ भ्रातरौ रामलक्ष्मणौ लक्ष्मणस्तु महातेजाः सत्त्ववान् शीलवान् शुचिः अब्रवीत् प्राञ्जलिर्वाक्यं भ्रातरं दीप्ततेजसम् स्पन्दते च दृढं बाहुः उद्विग्नमिव मे मनः प्रायशश्चाप्यनिष्टानि निमित्तान्युपलक्षये तस्मात् सज्जीभवार्यत्वं कुरुष्व वचनं हितं ममेव हि निमित्तानि सद्यः शंसन्ति सम्भ्रमम् येष वञ्जुलको नाम पक्षी परमदारुणः आवयोर्विजयं युद्धे शंसन्निव विनर्दति तयोरन्वेषतोरेवं सर्वं तद्वनमोजसा सञ्जग्ने विपुलः शब्दः प्रभञ्जन्निव तद्वनम् संवेष्टितमिवात्यर्थं गगनं मातरिश्वना वनस्य तस्य शब्दोऽभूत् दिवमापूरयन्निव तं शब्दं काङ्क्षमाणस्तु रामः कक्षे सहानुजः ददर्श सुमहाकायं राक्षसं विपुलोदरम् आसेदतुस्ततस्तत्र तावुभौ प्रमुखे स्थितं विवृद्धमसिरोग्रीवं कबन्धमुदरे मुखम् रोमभिर्निचितैस्तीक्ष्णैः महागिरिमिवोच्छ्रितं नीलमेघनिभं रौद्रं मेघस्तनितनिस्वनम् अग्निज्वालानिकासेन ललाटस्थेन दीप्यता महापक्ष्मेण पिङ्गेन विपुलेनायतेन च एकेनोरसि घोरेण नयनेनासुदर्शिना महादंष्ट्रोपपन्नं तं लेलिहानं महामुखम् भक्षयन्तं महाघोरान् रुक्षसिंहमृगद्विपान् घोरौ भुजौ विकुर्वाणम् उभौ योजनमायतौ कराभ्यां विविधान् गृह्य रुक्षान् पक्षिगणान् मृगान् आकर्षन्तं विकर्षन्तम् अनेकान् मृगयोथपान् स्थितमावृत्य पन्थानं तयोर्भ्रात्रोः प्रपन्नयोः अथ तौ समभिक्रम्य क्रोशमात्रे ददर्शतुः महान्तं दारुणं भीमं कबन्धं भुजसंवृतम्
कबन्धमिव संस्थानात् अतिघोरप्रदर्शनम् स महाबाहुरत्यर्थम् प्रसार्य विपुलौ भुजौ जग्राह सहितावेव राघवौ पीडयन् बलात् खड्गिनौ दृढधन्वानौ तिग्मतेजो वपुर्धरौ भ्रातरौ विवशं प्राप्तौ कृष्यमाणौ महाबलौ तत्र धैर्येण शूरस्तु राघवो नैव विव्यथे बाल्यादनाश्रयत्वाच्च लक्ष्मणस्त्वति विव्यथे उवाच स विषण्णः सन् राघवं राघवानुजः पश्य मां वीरविवशम् राक्षसस्य वशं गतं मयैकेन विनिर्युक्तः परिमुञ्चस्व राघवा मां हि भूतबलिं दत्वा पलायस्व यथा सुखम् अधिगन्तासि वैदेहीम् अचिरेणेति मे मतिः प्रतिलभ्य च काकुत्स्था पितृपैतामहीं महीं तत्र मां रामराज्यस्थः स्मर्तुमर्हसि सर्वदा लक्ष्मणेनैव मुक्तस्तु रामः सौमित्रिमब्रवीत् मास्मत्रासं कृथा वीरा न हि त्वादृग्विषीदति एतस्मिन्नन्तरे क्रूरः भ्रातरौ रामलक्ष्मणौ पप्रच्छ घननिर्घोषः कबन्धो दानवोत्तमः कौ युवां वृषभस्कन्धौ महाखड्गधनुर्धरौ घोरं देशमिमं प्राप्तौ मम भक्षावुपस्थितौ वदतं कार्यमिह वां किमर्थं चागतौ युवाम् इमं देशमनुप्राप्तौ क्षुधार्तस्येह तिष्ठतः सबाणचापखड्गौ च तीक्ष्णशृङ्गाविवर्षभौ ममास्य मनुसम्प्राप्तौ दुर्लभं जीवितं पुनः तस्य तद्वचनं श्रुत्वा कबन्धस्य दुरात्मनः उवाच लक्ष्मणं रामः मुखेन परिशुष्यता कृच्छ्रात् कृच्छ्रतरं प्राप्य दारुणं सत्यविक्रमा व्यसनं जीवितान्ताय प्राप्तमप्राप्यतां प्रियाम् कालस्य सुमहद्वीर्यं सर्वभूतेषु लक्ष्मण त्वाञ्च माञ्च नरव्याघ्र व्यसनैः पश्य मोहितौ नातिभारोऽस्ति कालस्य सर्वभूतेषु लक्ष्मण शूराश्च बलवन्तश्च कृतास्त्राश्च रणाजिरे कालाभिपन्नाः सीदन्ति यथा वालुकसेतवः इति ब्रुवाणो दृढसत्यविक्रमः महायशा दाशरथिः प्रतापवान् अवेक्ष्य सौमित्रिमुदग्रपौरुषम् स्थिरां तदा स्वां मतिमात्मना करोत् इति आर्षे
श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 69तमः सर्गः।